ऊर्ध्वसिंहासनस्थां च राधां गङ्गाधर्षसा सुस्निग्धां सुखदृश्यां च ज्वलन्तीम् ब्रह्मतेजसा असङ्ख्यब्रह्मणकर्त्रीम् आदिसृष्टे सनातनीं सदा कन्याभिनवयौवनाम् विश्ववृन्देनुरुपमां रूपेण च गुणेन च शान्तां कान्तामनन्तां तामाद्यतां सती शुभां सुभद्रां शुभगां स्वामी सौभाग्यसंयुताम् सौन्दर्यसुन्दरीं श्रेष्ठां सर्वासु सुन्दरीषु च कृष्णार्धाङ्गां कृष्णसमां तेजसा वयसात्विषा पूजितां च महालक्ष्मीं लक्ष्म्यालक्ष्मीश्वरेण च प्र चाद्यमानां प्रभया सभामेशस्य सुप्रभां सखी दत्तं च ताम्बूलम् भुक्तवन्तीं च दुर्लभम् अजन्यां सर्वजननीं धन्यां मान्यां च माणिनीं कृष्णप्राणादिदेवीं च प्राण प्रियतमां रमां दृष्ट्वा रासेश्वरीं तृप्तिं न जगाम सुरेश्वरी निमेषरहिताभ्यां च लोचनाभ्यां पपोचताम् एतस्मिन्नन्तरे राधा जगदीशमुवाच सा वाचा मधुरया शान्त विनीता सस्मिता मुने राधोवाच केयं प्राणेशकल्याणि सस्मिता त्वन्मुखाम्बुजं पश्यन्ते सस्मितं पार्श्वे च कामा वक्रलोचना मूर्चा प्राप्न पुलकांकितग्रह वस्त्रेण मुकमाच्छाद निरीक्षन तं चापीता सन्नीरीक्ष्य सकाम सस्म सदा मयि जीवते गोलोके भूता दुर्व्रत स्तिरीदृशे त्वमेव चैव दुर्वृत्तं त्वमेव चैव वा दुर्वृत्तं वारं वारं करोषि च क्षमां करोमि प्रेम्णा च स्त्रीजाधिनिग्धमानसा सङ्गृह्ये मां प्रियामिष्टां गोलोकाद्गच्छलम्पट अन्यथा न हि ते भद्रं भविष्यति व्रजेश्वर दृष्टस्त्वं विरजायुक्तो मया चन्दनकानने क्षमा क्षमा मया पूर्वं सखीनां वचनादहो त्वया मच्छब्दमात्रेण तिरोधानं कृतं पुरा देहं तत्याजविरजा नदी रूपा बभूवसा कोटियोजनविस्तीर्णा ततो दैर्घ्ये चतुर्गुणा अद्यापि विद्यमाना सा तव सत्कीर्तिरूपिणी गृहं मयि गतायां च पुनर्गत्वा तदन्तिके उच्चैरुरोदविरजे विरजे, विरजे चेति संस्मरन् तदातो सिद्धयोगिनी सालङ्कारामूर्तिमती ददातुभ्यं च दर्शनम् ततस्तां च समाक्षिप्य वीर्याधानं कृतं त्वया ततो भूवुस्तस्यां च समुद्रासप्तये वच दृष्टस्त्वं शोभया गोप्या युक्तश्चम्पककानने सद्यो मच्छ मात्रेण तिरोधानं कृतं त्वया शोभादेहं परित्यज्य जगामच्चन्द्रमण्डले ततस्तस्य शरीरं च स्निग्धं तेजो बभूवः संविभज्य त्वया दत्तं हृदयेन विधूयता रत्नाय किञ्चित् स्वर्णाय किञ्चिन्मणिवराय च किञ्चित् स्त्रीणामकाव्येभ्यः किञ्चिद्राज्ञे च किञ्चन किञ्चित् केसलयेभ्यश्च पुष्पेभ्यश्चापि किञ्चन फलेभ्यः पक्वे व्याह सश्य व्याश्चा पिकिंचना द्रपादे देव द्रपादे वा ग्रहे व्याश्च संस्कृते व्याश्च किंचना किंचन दृष्टस्त्वं प्रभया गोप्या युक्तो वृन्दावने वने, वने। सद्योमच्छब्दमात्रेण तिरोधानं कृतं त्वया प्रभादेहं परित्यज्य जगाम सूर्यमण्डले ततस्तस्य शरीरं च तीव्रं तेजो बभूवः संविभज्य त्वया दत्तं प्रेम्णा प्ररोदता पुरा विसृष्टं चक्षुषो कृष्णलज्जया मद्भयेन च हुताशनाय किञ्चिच्च यक्षेभ्यश्चापि किञ्चन किञ्चित् पुरुषसिंहेभ्यो देवेभ्यश्चापि किञ्चन किञ्चिद्विष्णोजनेभ्यश्च नागेभ्योऽपि च किञ्चन ब्राह्मणेभ्यो मुनिभ्यश्च तपस्वेभ्यश्च किञ्चन स्त्रीभ्यः सौभाग्ययुक्ताभ्यो यशस्वेभ्यश्च किञ्चन तत्तु दत्त्वा च सर्वेभ्यः पूर्वं प्ररोदितम् त्वया युतस्त्वं च दृष्टोऽसीरासमण्डले वसन्ते पुष्पशय्यायाम् माल्यवांश्चन्दनोक्षितः रत्नप्रदीपैर्युक्ते च रत्ननिर्माणमन्दिरे रत्नभूषणभूषाढ्यो रत्नभूषितया सह तया दत्तं च ताम्बूलं भुक्तवांश्च पुरा विभो सद्योमच्छब्दमात्रेण तिरोधानं कृतं त्वया